सर्वेभ्यो पुनरेकवारम् अस्मिन् सप्ताहे अपि आह्वानं स्वागतं च व्याहरामि। आगच्छन्तु। ब्रह्मश्री नरेन्द्र काप्रे वर्येण दत्तं ज्ञानदानं प्राप्नुमः। तत्पूर्वं प्रवचनस्य पूर्वं प्रारम्भ देशभक्तिगीतं वन्दे मातरम् एवं वेद मंत्रान् अपि पठित्वा अस्माकं कार्यक्रमस्य आरम्भं कुर्मः। अस्तु, प्रप्रथमम् अहं वन्दे मातरं गायामि, तदनन्तरं वेदमन्त्रान् अपि पठामि। अस्तु, धन्यवादः। वन्दे मातरम् वन्दे मातरम् सुजला सुफला मलयज शीतला सस्यश्यामला मातरम् वन्दे मातरम्। शुभ्रज्योत्स्ना पुलकितयामिनी पुल्लकुसुमित द्रुमदलशोभिनी सुहासिनी सुमधुरभाषिणी सुखदां वरदां मातरम् वन्दे मातरम् वन्दे मातरम्। ॐ गणनां त्वा गणपतिगुं हवामहे कविं कवीनामुपवश्रमस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीद सादनम्। महागणाधिपतये नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनावमित्र्यवतु। ॐ श्रीमहासरस्वत्यै नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ शान्ति शान्ति शान्तिः। मातृदेवो भव पितृदेवो भव
आचार्य देवो भव अतिथि देवो भव। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। अस्तु, धन्यवादः। पुनरेकवारं स्वागतं व्याहरामि। अस्माकं गुरुवर्यः संस्कृतभारती तेलङ्गाणाप्रान्तस्य गौरवाध्यक्षः ब्रह्मश्री नरेन्द्र काप्रेवर्यं चरणस्पर्शं कृत्वा अस्माकं प्रवचनं ज्ञानदानं च आरम्भं करोतु इति प्रार्थयामि। धन्यवादः। महोदय प्रणमामि। आरम्भं करोतु। अन्म्यूट् करोतु। इदानीं श्रूयते वा? आं श्रूयते महोदय। अस्तु, आरम्भं कुर्मः खलु? आं महोदय, आरम्भं कुर्वन्तु कृपया। अस्तु, उत्तमम्। धर्मदृढस्तब्धमूलः वेदस्कन्धः पुराणशाखाढ्यः क्रतुकुसुमः मोक्षफलः मधुसूदनपादपो जयति। सभायै नमः। वेदसंस्कृतिसमितिः संस्कृतप्रचाराय संस्कृत अभ्यासाय संस्कृतेः परिरक्षणाय संवर्धनाय पोषणाय निरन्तरं प्रयत्नरता संस्था प्रति सप्ताहे शनिवासरे भानुवासरे च वेदानां शास्त्राणां संस्कृतेः अभ्यासः परिचयः चिन्तनं विचारः आवश्यकः इति अवसरमिदं कल्पयति। अस्मिन् अवसरे शनिवासरे आङ्ग्लभाषायां चिन्तनं भवति, भानुवासरे संस्कृतभाषायां चिन्तनं प्रचलति। तद् अस्मिन् भानुवासरे संस्कृतभाषामाध्यमेन वेदशास्त्रचिन्तनान्तर्गतम् इदानीं प्रचलति सदाचारस्वरूपम् इति अंशम् अधिकृत्य ग्रन्थानुरोधेन यथामति चिन्तनम्। अस्मिन् चिन्तने एतावत्पर्यन्तं वयं प्रातस्मरणप्रभृति दिवसस्य षष्ठे भागे सप्तमे भागे च कर्तव्यत्वेन विहिताः ये धर्माः
यत् कार्यं तेषां विषये चिन्तनं कुर्वन्तः आगताः। तदस्मिन् चिन्तनोपक्रमे अद्य सप्तमभागस्य अन्ते पुनः अष्टमे भागे च किं कर्तव्यं, तत्र के सदाचाराः इति विषये वयं चिन्तनं कुर्मः। तत्पूर्वम् इदानीं वैशाख शुक्ल एकादशी अद्य इदानीं चलति नृसिंह जयंती अंगत्वेन नवरात्रोत्सवः। परह्यः सीता जयंती जानकी जयंती इति आसीत्। तत्पूर्वं गंगा सप्तमी इति आसीत्। पुनः परश्वः नृसिंह जयंती, भगवतः नृसिंहस्य अवतरणं प्रह्लादस्य रक्षणाय, दुष्टसंहाराय, धर्मस्य संस्थापनाय सः दिवसः वैशाखशुद्धत्रयोदशी। तदनन्तरं पूर्णिमायां नैके विशेषाः, यथा बुद्धस्य जन्म, शंकराचार्याणां कैलासगमनं, तदनन्तरं वैशाखकृष्ण प्रतिपद्यां काञ्चीपरमाचार्याणां जयन्त्युत्सवः, अन्ये अपि केचन विशेषाः अस्मिन् सप्ताहे सन्ति। विशेष्य ये अग्नीनाम् आधानं कर्तुम् इच्छन्ति तेषां कृते वैशाखपूर्णिमा अत्यन्तं महत्वपूर्णं पर्वदिनं। तथा च अग्निष्टोमादियज्ञानाम् अनुष्ठानार्थम् उत्तमः एषः कालः। तथैव विवाहानाम्, उपनयनानां, प्रतिष्ठानां, गृहप्रवेशानां सुमुहूर्तकालोऽयम्। अस्मिन् वत्सरे गुरुशुक्रयोः अस्तकारणेन विवाहादिसुमुहूर्ताः न सन्ति, किञ्च अन्ये सर्वे उत्सवाः अवश्यम् अस्मिन् सप्ताहे भवन्ति। ततश्च एतेषां श्रेष्ठानां पुण्यपुरुषाणां स्मरणस्य अयं कालः, पूजनस्य अयं कालः। तदस्मिन् सन्दर्भे वयं दिवसस्य सप्तमे भागे सत्सङ्गः कर्तव्यः इति विधानम् अस्माभिः दृष्टम्। सत्सङ्गस्य महिमा सर्वत्र वर्णितः अस्ति, सर्वे जानन्ति। सत्सङ्गेन किं न सिद्ध्यति, अपि तु दुष्टाः अपि, मूर्खाः अपि, पापात्मानः,
नैके जनाः जीवाः केवलं सतां संगकारणेन सन्मार्गे चलन्ति, पापं नाशयन्ति, धर्मं कीर्तिम् अर्जयन्ति, सत्संगात् ज्ञानं प्राप्य आत्मानं जगत् परमात्मानं च अवगन्तुं प्रयतन्ते। सत्संगादेव इन्द्रियाणां संयमः, अंतरिंद्रिय निग्रहात्मकस्य शमस्य, बहिरिंद्रिय निग्रहात्मकस्य दमस्य च अभ्यासः, वैराग्यस्य अभ्यासः, साधनानाम् अभ्यासः, भगवच्चिन्तने रतिः प्रीतिः निरन्तरं वृत्तिश्च एवं अनेकानि उत्तमोत्तमानि सुफलानि भवन्ति सत्संगस्य। तदर्थं दुष्टसंगः परिहर्तव्यः, सतां संगः प्रयत्नेन प्रार्थनीयः। वेदशास्त्रपुराणेषु सर्वत्र सत्संगस्य माहात्म्यं सर्वसाधनानाम् अपेक्षया अधिकतया उत्तमतया प्रामुख्येन वर्णितम् अस्ति। वयं सर्वे जानीमः। सतां संगो हि दुर्लभः, लव तुलयामलवेनापि न स्वर्गं न पुनर्भवम्। भगवद्भक्तिभक्तानां मर्त्यानां किमुताशिषः। एवं सत्संगस्य महिमानं भागवते अपि वर्णितः। एवं प्रकारेण सतां संगः नाम सज्जनानां संगः इति एकः अंशः। सत् नाम शास्त्राणि पुराणानि, तेषां संगः नाम श्रवणं पठनं, सः सत्संगः इति। तथैव सत् नाम परमात्मा। ओम तत्सदिति निर्देशः ब्रह्मणस्त्रिविधः स्मृतः। सत् इति परमात्मनः स्वरूपं नाम च। तर्हि सत् संगः नाम परमात्म संगः, एषः अपि अर्थः। एतत् सर्वं विहितमस्ति चेत् सत्संगेन सह निषिद्धं किं? तर्हि दुष्टानां संगः। सतां संगः भवति, तेन सह सामान्यानां दुष्टानामपि संगः भवति। तथा चेत् अधिकः लाभः न। सतां संगे यथा दुष्टानाम् असंगः भवेत्, दुष्टेभ्यः दूरे स्थितिः भवेत्, तथैव असत् अनित्यम् अधर्मः एतेभ्यः अपि दूरे स्थातव्यं भवति।
यतो हि एकस्य संगः कर्तव्यः चेत् अपरस्य असंगः आवश्यकः। सतः यथा प्रकाशे भवामश्चेत् अंधकारस्य त्यागः कर्तव्यः। प्रकाशः अपि भवेत् अंधकारः अपि भवेत्। कथं सिद्ध्यति? यत्र प्रकाशो भवति ततः अंधकारः नश्यति। तथैव यत्र यदा सतां संगः, सच्छास्त्राणां संगः, सज्जनानां संगः, सत्यस्य न्यायस्य धर्मस्य सत्परमात्मनः संगः, तस्मिन् समये रजोगुणस्य तमोगुणस्य असतः अनित्यस्य परमात्म भिन्नस्य सर्वेषाम् असंगः अपि आवश्यकः। यावत् पर्यन्तम् संसारे विद्यमान पदार्थेभ्यः सुखेच्छा भवति तावत् पर्यन्तम् तेषां विषये अप्रीतिः, त्यागभावः, वैराग्यम्, कुत्सितभावः तेषाम् अलोपभोगे अवांछा अनिच्छा एतत् सर्वं नैव सिद्ध्यति। सतां संगः इत्युक्तौ एतत् सर्वम् अपि आवश्यकम्। असद्भ्यः निवृत्तिः, दुर्जनेभ्यः निवृत्तिः, रजोगुणेभ्यः तमोगुणेभ्यः तत्कार्येभ्यः निवृत्तिः, दुष्टजनेभ्यः निवृत्तिः। एतत् सर्वमपि सत्संगरूपेण अस्माभिः चिन्तनीयं भवति। अन्ततः वदन्ति विज्ञानेश्वरीये अहश्शेषं समासीत शिष्टैः इष्टैश्च बन्धुभिः। विद्यमानः दिवसस्य शेषभागः इष्टजनैः सह शिष्टजनैः सह बन्धुभिः सह यापनीयः। यदि व्यवहारकार्याणि आवश्यकानि तर्हि तदर्थम् एषः समयः, तत्सर्वं साधनीयं। व्यवहारः शुद्धेन द्रव्येण, शुद्धेन मनसा, शुद्धसङ्कल्पेन कार्यः। तत्र मनसि अन्यत्, वचसि अन्यत्, कर्मणि अन्यत् एवं न भवेत्। अपि तु यत् मनसि अस्ति तदेव वाचा वक्तव्यं, तदेव कार्यं कर्तव्यम्। एवं यद् आचरणं तत् सदाचरणम् इति, सद्वृत्तमिति, सतां स्वभावः इति, सज्जनानां लक्षणानि इति वयं ज्ञास्यामः। सज्जनानां वृत्तं कीदृशं भवति तद्विषये किञ्चित् स्मरामि, तदुक्त्वा अग्रे गच्छामः। अनिन्दा परकृत्येषु स्वधर्म परिपालनम्
दया भूतेष्वलोलुप्त्वम् अनिंदा परकृत्येषु स्वधर्म परिपालनम्। अस्तु इदानीं न स्मरति। तत्र अन्ते वदन्ति सनातने वर्त्मनि साधु तिष्ठताम् अयं हि पन्था गृहमेधिनां मतः अनेन गच्छन् नियतं महात्मभिः इमं च लोकं परमं च विन्दति। यः सनातनः वैदिकः धर्ममार्गः अस्मिन् मार्गे साधु तिष्ठतां सम्यक्तया भवितव्यं चलनीयम्। अयं हि पन्थाः गृहमेधिनां मतः। ये गृहस्थ धर्मे जीवन्ति तेषां कृते एषः एव जीवनमार्गः। अनेन गच्छन् नियतं महात्मभिः। पूर्वं ये महात्मानः आसन् ते सर्वे अनेन सनातन वैदिक मार्गेण जीवन्तः एव उत्तमां कीर्तिम् उत्तमां गतिं प्राप्तवन्तः। अतः अस्माभिरपि तेनैव मार्गेण गन्तव्यम्। सः एव उत्तमः मार्गः इति संक्षेपतः पश्यामः। इदानीं दिवसस्य अष्टमे भागे किं कर्तव्यं तत्र पारिजातकारस्य वचनानि एवं सन्ति। दृश्यमाने रवौ चैकम् अदृश्ये द्विमुहूर्तकम् सन्ध्याकालस्य विज्ञेयः तत्र सर्वं समाचरेत्। यावत्पर्यन्तं सूर्यः दृश्यति ततः आरभ्य मुहूर्तद्वयात्मकः सन्ध्याकालः यावत् सूर्यम् अदृश्यः भवति तस्मिन् काले सन्ध्याकाले सर्वं समाचरणीयम्। अस्मिन्नेव अंशे दक्षस्य वचनमेवमस्ति। रवेः अस्तमयात् पूर्वं घटिकैका यदा भवेत् सायं सन्ध्याम् उपासीत कुर्यात् होमं च पूर्ववत्। सूर्यास्तात् प्राक् अर्धघण्टा पूर्वं यदा भवति नाम अर्धघण्टानन्तरं सूर्यास्तः अस्ति इति ज्ञात्वा तदा सायं सन्ध्योपासनम् आरब्धव्यम्। तस्मिन्नेव समये सायंकालीनः होमः सन्ध्यावन्दनोत्तरम् आचरणीयः। स च होमः त्रिविधः भवति। ब्रह्मचारिणां कृते अग्निकार्यम् इति समिदाधानरूपः होमः भवति। सामान्यगृहस्थानाम् औपासनम् इति औपासनाग्नौ होमः कर्तव्यः भवति यस्य औपासनम् इत्येव नाम भवति। ये पुनः अत्यन्तं श्रद्धया वेदम् अधीत्य वेदार्थं ज्ञात्वा वेद विहितानि कर्माणि अनुष्ठेयानि इति दृढं संकल्प्य यागार्थं प्रवर्तन्ते ते आदौ अग्नीनाम् आधानं कुर्वन्ति। यतो हि आहितेष्वग्निषु एव सर्वेपि यज्ञाः सिद्ध्यन्ति। तत्र आधानं नाम स्थापनं स्वीकारः तत्र विहारं प्रकल्प्य आयतनानि निर्माय द्वेदिं विरच्य सुमुहूर्ते
अग्नीनाम् आधानम् एषः एकः अत्यन्तं श्रेष्ठः विधिः जीवने भवति। पूर्वस्यां दिशि चतुरस्रे आयतने कुंडे आहवनीयः अग्निः इति स्थापितो भवति। ततः पश्चिम दक्षिणे अन्वाहार्यपचनः अथवा दक्षिणाग्निः इति अर्धवृत्तकुंडे स्थापितो भवति। पश्चिम भागे वृत्ताकारे आयतने गार्हपत्याग्निः इति नाम्ना अग्निः आहितो भवति। त्रयाणाम् अज्ञायतनानां संधानकर्त्री वेदिः। वेदी स्वर्गरूपा, बहिर्भूमि भूलोका, भूलोकस्था, अग्नयः नाम देवलोकाः पितृलोकाः। एवं सर्वलोकानां तत्र कल्पनेन अत्यन्तम् उदात्तबुद्ध्या सर्वान् भोगान् परित्यज्य केवलं वेद प्रतिपादित धर्मानुष्ठाने एव ये सक्ताः ते प्रवर्तन्ते। एवं आधाने आधानानन्तरं प्रतिनित्यं सायं प्रातः पयसा होमः क्रियते। तदर्थं धेनुः आवश्यकी। सा च धेनुः होमधेनुः यज्ञधेनुः इति कथ्यते। तस्याः दोहनद्वारा प्राप्तेन क्षीरेण होमः क्रियते। सा धेनुः अग्निहोत्री इति नाम्ना वेदे प्रसिद्धा अस्ति। यः अग्नीनाम् आधानं करोति सः आहिताग्निः इति। यस्याः धेन्वाः क्षीरेण प्रातः सायं होमः भवति नाम आहुतिः दीयते, सा धेनुः अग्निहोत्री इति नाम्ना वेदे प्रसिद्धा। स च होमः अग्निहोत्रानुष्ठानम् इति नाम्ना प्रसिद्धः। अग्नौ अस्मिन् कर्मणि हूयन्ते इति अस्य कर्मणः नाम अग्निहोत्रम्। एषः अग्निहोत्रस्य कालः। ये पुनः औपासनं कुर्वन्ति अग्निहोत्रं कुर्वन्ति तेषां कृते कश्चन विशेषः। सायं स्नानं गृहस्थभिन्नस्य एव तदुक्तं संध्यारत्ने। संध्यारत्नम् इति कश्चन ग्रन्थः। तस्मिन् ग्रन्थे एवं वचनमस्ति। प्रातर्नित्यं शुचिभिरुदकैः स्नानमुक्तं द्विजानां मध्याह्नेऽपि स्मृतमिह बटोः दृश्यते शक्तता चेत् सायंकाले मुखकरपदक्षालनं स्यात् तदर्थं स्नानं कैश्चिन्मुनिभिरुदितं गेहि वर्जं द्विजातेः। द्विजानां शुचिभिः उदकैः प्रातः नित्यं स्नानम् उक्तम्। ब्राह्मणानां क्षत्रियाणां वैश्यानां शूद्राणां सर्वेषाम् अपि पवित्रैः उदकैः नित्यं प्रातः काले स्नानं शास्त्रेण उक्तम्। मध्याह्नेऽपि स्मृतम्
बटोः गृहस्थानाञ्च मध्याह्ने अपि शक्तिः अस्ति चेत् स्नानं विहितमस्ति। तेषां कृते सायंकाले प्रत्यक्षं स्नानं नित्यम् आवश्यकम् इति न। तर्हि सायं सन्ध्यावन्दनात् पूर्वं किं कर्तव्यम् तद्वदन्ति। सायंकाले मुखकरपदक्षालनं, मुखस्य हस्तयोः पादयोः क्षालनं कृत्वा सन्ध्यावन्दनं कर्तव्यम्। किंच ये मुनिवृत्त्या जीवन्ति, ये वानप्रस्थाश्रमे अथवा संन्यासाश्रमे सन्ति, ये च ब्रह्मचारिणः, ये च अग्निहोत्रिणः, तेषां कृते सायंकाले अपि स्नानं नियतम् अस्ति। तस्मिन्नेव विषये महर्षेः आश्वलायनस्य वचनं दर्शयन्ति। अग्निहोत्रिणस्तु त्रिकालं स्नानम् आवश्यकम्, तदुक्तम् आश्वलायनेन। स्नानं त्रिश्रवणं कुर्युः यत्नादेव अग्निहोत्रिणः। अग्निहोत्रिणस्तु प्रयत्नेन त्रिषु समयेषु स्नानं कुर्युः। तत्र सायं सन्ध्यायां कश्चन विशेषः एवं वदन्ति। घटिका एका अवशिष्टा स्यात्, रवेः अस्तमितस्य च प्रक्षाल्य पाणिपादं च द्विराचान्तः शुचिर्भवेत्। यदा एका घटिका अवशिष्टा भवति, सूर्यस्य अस्तात् पूर्वं तदा एव हस्तपाद प्रक्षालनं कृत्वा शुचिर्भूत्वा आसने उपविश्य द्विराचमनपूर्वकं प्राणासीनः प्राङ्मुखः उपविश्य प्राणायाम पुरस्सरं पूर्वोक्त विधिना सायं संध्यां समाचरेत्। सायं संध्यानुष्ठानं कुर्यात्। अग्रे वदन्ति सूर्यास्तोत्तरं गौणकाले सायं संध्याकरणे उदङ्मुखता एव। यदि सायंकाले संध्यावन्दनं मुख्य समये न भवति, केनचित् कारणेन विलम्ब स्यात्, गौणकाले संध्यावन्दनम् अनुष्ठीयते, तर्हि गौणकाले संध्यावन्दनम् उत्तरमुखो भूत्वा कुर्यात्। रात्रौ उदङ्मुखः कुर्यात्, देवकार्यं सदैव हि इति गौतमोक्तिः। एवं महर्षेः गौतमस्य वचनम् इति। केचन वदन्ति एतत् सर्वम् आवश्यकं नास्ति। अस्तु, अग्रे सायं संध्या विषये ये विशेषाः तान् वदन्ति। यथा प्रातः संध्या समये सूर्यश्च मामन्युश्च मन्युपतयश्च मन्युपतयेभ्यः एवं मंत्राः सन्ति। मन्युकृतेभ्यः पापेभ्यो रक्षन्तां यद्रात्र्या पापमकारशं मनसा वाचा हस्ताभ्यां पद्भ्यामुदरेण शिश्ना रात्रिस्तदवलुम्भतु यत्किञ्च दुरितं मयि इदमहं माममृतयोनौ सूर्ये ज्योतिषि जुहोमि स्वाहा इति प्रातः संध्या समये मन्त्राचमनस्य मन्त्रः। तस्मिन् मन्त्रे किञ्चित् परिवर्तनं कृत्वा सायं सन्ध्यावन्दने मन्त्रः पठनीयः। तत्र सूर्यपदस्थाने अग्निपदं योजनीयम्। अग्निश्च मामन्युश्च मन्युपतयश्च मन्युकृतेभ्यः पापेभ्यो रक्षन्ताम्
रात्रिपदस्थाने अहः पदं योजनीयम्। तेन यदन्नः पापमकारषं मनसा वाचा हस्ताभ्यां पदभ्यामुदरेण शिस्ना अहस्तदवलुम्बतु यत्किञ्च दुरितं मयि इदमहं माममृतयोनौ सत्ये ज्योतिषि जुहोमि स्वाहा। सूर्ये ज्योतिषि इति प्रातःकाले, सूर्ये इति पदस्थाने, सत्ये ज्योतिषि इति सायंकाले वर्तते। एवं मन्त्राचमनस्य विशेषः। तथैव सायं सन्ध्यानुष्ठाने गायत्री जपः कथं तद्विषये विशेषः आचार्याः वदन्ति। अर्धास्तमिते मण्डलम् आ नक्षत्रदर्शनात्। यदा सूर्यमण्डलम् अर्धम् अस्तं गच्छति, अर्धं दृश्यते, तदारभ्य तस्मिन् समये जपस्य आरम्भः भवति। जपस्य अङ्गत्वेन अर्घ्यप्रदानं, मुद्राः, न्यासाः, तर्पणादिकं सर्वमपि पूर्वमेव समाप्य आसनविधिं कृत्वा माला संस्कारादिकं सर्वं विधाय सूर्यमण्डलं यदा अर्धम् अस्तम् एति तदा जपस्य आरम्भः कर्तव्यः। स च जपः यावत्पर्यन्तम् आकाशे नक्षत्राणि दृश्यन्ते तावत्पर्यन्तं कर्तव्यः। तत्र जपसंख्या निर्देशो नास्ति, अपि तु कालस्य निर्देशः अस्ति। कालस्य निर्देशः अपि घटिपलादिषु वर्णितः नास्ति, अपि तु प्रकृतिम् आश्रित्य कालनिर्णयः सूचितः। सूर्यमण्डलं दृश्यते, आरम्भः भवेत्, अनन्तरं सूर्यमण्डलम् अस्तं गच्छति, शनैः शनैः प्रकाशः नश्यति, शनैः शनैः अन्धकारः आरप्स्यते, तदनन्तरं शनैः शनैः आकाशे नक्षत्राणि दृश्यन्ते। कदाचित् 25 निमेषानन्तरं नक्षत्रदर्शनं भवति, कदाचित् अर्धघण्टा भवति, अत्यधिकं चेत् 24 निमेषाः। सूर्यमण्डलस्य अस्तानन्तरं नक्षत्रमण्डलदर्शनमध्ये समयः 20 निमेषप्रभृति 24 निमेषपर्यन्तं भवति। ऋतुभेदेन, मध्यरेखाभेदेन दक्षिणगोलार्धे उत्तरगोलार्धे अनेन क्रमेण कश्चन भेदः भवति। दक्षिणायन उत्तरायण कारणेन कश्चन भेदः भवति। किञ्च तावत्पर्यन्तं गायत्री जपः विधेयः इति सायं सन्ध्यावन्दने जपस्य नियमः कृतः। जपसमये उपविश्य जपः कर्तव्यः। प्रातः सन्ध्यायाम् उत्थाय स्थित्वा जपः कर्तव्यः इति अस्ति। प्रातः सन्ध्या समये मालायाः स्थानं हृदयदेशः इति वर्णितः। किञ्च सायं सन्ध्या समये मुखसमीपे माला भवेत्, हस्तः भवेत्, उपविश्य जपः कर्तव्यः। तदानीं वायव्यां दिशि मुखं भवेत् इति सूत्रकाराणाम् आशयः। अन्यः कश्चन विशेषः सायं सन्ध्या बहिर्जले। अग्निहोत्रिणां सायं सन्ध्या गृहे एव भवति, स्नानं सन्ध्यानुष्ठानं। किञ्च ये अग्निहोत्रिणः न सन्ति ते अन्ये सर्वे गृहस्थाः सायं सन्ध्यानुष्ठानं प्रयत्नेन बहिर्जले कुर्युः। नाम ग्रामसमीपे यत्र नदी अस्ति, यत्र तटाकः अस्ति, यत्र वापी अस्ति, यत्र निर्झरः अस्ति, यत्र जलप्रवाहः अस्ति, तत्र
गत्वा हस्तपादमुखप्रक्षालनपूर्वकं सायं सन्ध्यावन्दनं गायत्री जपः कर्तव्यः। तच्च सर्वे मिलित्वा एकत्र उपविश्य प्रतिनित्यं सर्वेषां सायं संध्या समये मेलनं भवेत्। एवं सामाजिकी ग्राम जीवनस्य व्यवस्था अपि सदाचार निमित्तेन धर्मशास्त्रकाराः चिन्तितवन्तः बोधितवन्तश्च। तदपि अस्मिन् समये अस्मिन् सन्दर्भे अवश्यम् अवधातव्यम्। प्रतिनित्यं सर्वे परस्परं मिलेयुः, परस्परं संलापाः भवेयुः, वार्तानाम् आदानप्रदानं भवेत्, भगवत्स्मरणं, धर्मकार्यं, समाजकार्यं, देवकार्यं तद्विषये विचारः भवेत्। तदर्थं सर्वे एकत्र आगच्छेयुः। तस्य विधानमेव कृतं सायं संध्या बहिर्जले। पुनश्च ग्रामः अपि जलसमीपे स्यात्, ग्रामसमीपे जलाशयः स्यात् इति ग्रामनिर्माणस्यापि निर्देशः अस्ति। यस्य ग्रामस्य समीपे जलाशयः अथवा जलप्रवाहः अथवा नदी न भवति तं ग्रामं कुग्रामम् इति वदन्ति। अस्तु, एवं प्रकारेण सायं संध्या अनुष्ठान विषये अनेके विशेषाः अत्र प्रतिपादिताः। अत्र वचनानि अहं पठामि, कृपया श्रूयन्ताम्। अर्धास्तमित आदित्ये पश्चिमस्य य उत्तरः भागस्तन्मुख आसीनः सावित्रीं वाग्यतो जपेत्। एवम् एकं वचनमस्ति। पुनः अन्यत्र धृत्वा पवित्रं सम्प्रोक्ष्य जपस्थानं कुशोदकैः आधारादीन् नमस्कृत्य कुशाग्रैरासनं ततः बद्ध्वा पद्मासनं वापि स्वस्तिकं वा यथा विधि दिशोष्टधा विभक्तायाः प्रतीच्या भागसप्तकम् हित्वा दक्षिणतोऽन्यस्तु योष्टमो भाग उत्तरः अस्याभिमुखतो विप्रः भूत्वा प्रयतमानसः जपन्नासीत सावित्रीं सन्ध्याकृत्यमतन्द्रितः प्रातरमध्याह्नयोस्तिष्ठन् गायत्रीं जपमाचरेत् ऊर्ध्वजानुस्तु सायाह्ने ध्यानालोकन तत्परः। एवं अस्मिन् विषये वचनानि सन्ति। एवं प्रकारेण संध्यावन्दनान्तर्गतम् अर्घ्यप्रदानं मन्त्राचमनं गायत्री जपं समाप्य अग्रे उपस्थानं कर्तव्यम्। तत्र विशिष्य सायं सन्ध्योपस्थाने वारुणानां मन्त्राणां पाठः आवश्यकः। यतोहि सूर्यास्तानन्तरं सः मित्रः नाम सूर्यः समुद्रं प्रविश्य तिष्ठति। तस्मात् सायं सः सूर्यः वरुण इति नाम्ना स्तोतव्यः भवति। वरुणः इत्युक्तौ सूर्यस्य एव रात्रिकाले नाम भवति। यतो हि सः समुद्रे प्रविशति अत एव पुनः प्रभाते प्राक् समुद्रात् उदेति। प्राक् पर्वतात् उदेति।
तस्मादेव अरुणाचलः, अचलः नाम पर्वतः, अरुणः अचलः नाम अरुणः यतः उदेति सः अरुणाचलः। एवं प्रकारेण सायंकाले वारुणीमन्त्रैः उपस्थानं कृत्वा अनन्तरं दिग्वन्दनादिकं यथा प्रातः सन्ध्यायां तथैव सायं सन्ध्यायाम् अपि कर्तव्यम् इति सायं सन्ध्योपासनस्य सामान्यतः संक्षेपेण निरूपणं। यतो हि प्रातः सन्ध्या निरूपणं विस्तरेण वयं श्रुतवन्तः, तत्र ये विशेषाः तावन् तेषाम् एव अत्र किञ्चित् चिन्तनं, प्रश्नानुरोधेन इतोपि अधिकं चिन्तनं भवितुमर्हति, अन्यथा एतावता अलम्। अनन्तरं रात्रेः प्रथमः भागः प्रदोषः इति सन्ध्यासमयः इति वदामः। अस्मिन् समये औपासनं कर्तव्यं भवति, अग्निकार्यं कर्तव्यं भवति, अग्निहोत्रं कर्तव्यं भवति। तत्सर्वम् अस्माभिः इतः पूर्वमेव श्रुतम्। तत्र सायं सन्ध्यावन्दनात् परम् आहिताग्नीनां गृहं गत्वा अग्निहोत्रसमये गार्हपत्यस्य दक्षिणाग्नेः आहवनीयस्य दर्शनेन सर्वदेवता दर्शनफलं सर्वतीर्थस्नानफलं लभते इति शास्त्रे प्रसिद्धमस्ति। युगपत् सर्वतीर्थानि युगपत् सर्वदेवताः द्रष्टुमिच्छसि चेद्राजन् अग्निहोत्री गृहं व्रज, आहिताग्निगृहं व्रज। एवं प्रकारेण शास्त्रवचनं प्रसिद्धम्। अतः पूर्वं ग्रामेषु विशिष्य क्षेत्रेषु तथैव अग्रहारेषु जनानाम् एवम् आचारः भवति स्म, नियमः भवति स्म, आचरणं भवति स्म। सायं पुराणश्रवणानन्तरं नदीतीरं गत्वा तत्र स्नानं सन्ध्यावन्दनादिकं कृत्वा स्तोत्रपाठादिकं लोकवार्ताः एतत् सर्वं समाप्य गृहगमनसमये मध्ये मार्गे आहिताग्नीनां गृहेषु गत्वा होमसमये अग्नीनां दर्शनं, तत्र परिचर्या नाम सेवा, यथाशक्ति दानं, होमधूमस्य अवघ्राणं, तद्वारा पापनिवारणं पुण्यार्जनम् एवं सर्वं कृत्वा एतदेव सर्वदेवता दर्शनम् इति मन्यन्ते स्म पूर्वजाः अस्माकम्। आहिताग्नीनां गृहाणि नाम देवतायतनानि। यतो हि एते त्रयः अग्नयः देवानां मुखस्थानीयाः, देवतानां सर्वस्वं तत्र भवति। त्रयस्त्रिंशद्देवताः अपि तत्र वसन्ति। मंत्ररूपाः देवताः, अग्निरूपाः देवताः, सच्चिद्रूपाः देवताः अग्निहोत्रशालायां
वसन्ति इति शास्त्रवचनानुसारेण अस्माकं पूर्वजानां विश्वासः। तदनुसारेण नित्यम् अनुष्ठानम् आचरणं च तेन तृप्तेः आनन्दस्य च अनुभवः। अद्य होमसमये अहम् आहिताग्निगृहं गत्वा तत्र गार्हपत्यस्य आहवनीयस्य अन्वाहार्यपचनस्य दर्शनेन सर्वदेवतादर्शनफलं प्राप्तवान् अहम्। तत्रत्य धूमावघ्राणनेन सर्वपापनिवृत्तिः संपन्ना। इदानीम् अहं देवदर्शनेन निष्पापः इति अत्यन्तं प्रसन्नेन मनसा जनाः प्रार्थयन्ते स्म। काण्डद्वयोपपाद्याय कर्म ब्रह्मस्वरूपिणे स्वर्गापवर्गदात्रे च यज्ञेशाय नमो नमः। एषः ईशः, यज्ञरूपः ईशः नाम सर्वस्यापि विश्वस्य नियन्ता, उत्पादकः, पालकः, रक्षकः, शिक्षकः, संहारकश्च एषः एव यज्ञेशः वेदेन बोधितः। वेदेन तस्य रूपद्वयं बोधितम्। एकं कर्मकाण्डरूपं साधनं प्राप्तेः, अपरं ज्ञानकाण्डसाधनं तस्य प्राप्तेः। ब्रह्मचारिणां गृहस्थानां कृते कर्मकाण्डानुष्ठानं, वनिनां सन्यासिनां कृते ज्ञानकाण्डस्य आश्रयः। एवं काण्डद्वयस्य प्रतिपादनं करोति सर्वदेवात्मा वेदः। स च कर्मानुष्ठानेन स्वर्गं प्रयच्छति, ज्ञानाभ्यासेन मोक्षं प्रयच्छति। एवं स्वर्गस्य मोक्षस्य च अनुग्राहकः एषः यज्ञेशः। तस्मै यज्ञेशाय नमस्कुर्मः। एवं प्रकारेण नमस्कुर्वन्ति स्म अस्मत्पूर्वजाः प्रतिनित्यम् अग्रहारेषु, ग्रामेषु, क्षेत्रेषु विचित्य विचित्य यत्र आहिताग्नयः वसन्ति, यत्र नित्यम् अग्निहोत्रं भवति तत्र गच्छन्ति स्म। तत्र च नमस्कारत्रयं कुर्वन्ति स्म। नमस्ते गार्हपत्याय, हे गार्हपत्याग्ने ते नमः। नमस्ते दक्षिणाग्नये, नमः आहवनीयाय महावेद्यै नमो नमः। एषः साक्षात् भुवर्लोकः स्वर्लोकः दूरे कुत्रचिदस्ति इति वयं सामान्यतया वदामः, दर्शयामः। किञ्च वेदः दर्शयति भूर्लोकः अत्रैव अस्ति, भुवर्लोकः अत्रैव अस्ति, सुवर्लोकः अपि अत्रैव अस्ति। अत्र नाम आहिताग्निनां गृहे विहारे अज्ञायतनेषु विहारस्य यः बहिर्भागः सः भूर्लोकः, विहारभागः भुवर्लोकः, वेदि मध्ये त्रिषु अग्निषु मध्ये यः वेदि भागः सः स्वर्लोकः। एवं त्रयाणां लोकानां, त्रिलोकस्थानां देवतानां दर्शनं
अत्रैव प्रतिनित्यं सायं संध्या समये कर्तव्यम् एवम् अस्मत्पूर्वजानां सदाचारः तादृशस्य धर्मस्य पुनः स्थापनं ग्रामे ग्रामे क्षेत्रे क्षेत्रे अग्रहारे अग्रहारे आवश्यकमस्ति। तदर्थमेव भगवत्पूज्यपादाः शङ्कराचार्याः चतुर्षु दिक्षु मठानां स्थापनं तत्र पीठानां प्रकल्पनं पीठे आचार्याणाम् उपवेशनं तेषां द्वारा धर्मस्य प्रबोधनं वैदिकानाम् आहिताग्नीनां कर्मानुष्ठातॄणां ब्रह्मचिन्तकानां संरक्षणं पोषणं तेषां अध्ययन अध्यापनादिकं सर्वं सञ्चाल्यमानं भवति मठेभ्यः। एवम् अत्यन्तम् उत्तमं स्वरूपं कुटुम्बजीवनस्य समाजजीवनस्य ग्रामजीवनस्य देशजीवनस्य च वैदिकसदाचारे प्रतिपदं प्रतिक्षणं चिन्त्यमानं भवति चिन्तितं भवति। एवं सर्वं कृत्वा सायंकाले गृहागमनात् पूर्वं वृद्धानाम् अग्नीनां देवतानां यतीश्वराणां गवां दर्शनं कर्तव्यम्। एवं केचन नियमाः केचन सदाचाराः बोधिताः सन्ति। तदेव नारदीय बृहन्नारदीय पुराणे एवं वदति सभायां यज्ञशालायां देवतायतनेष्वपि प्रत्येकं तु नमस्कारः हन्ति पुण्यं पुराकृतम्। यावत् संध्यावन्दनम् अग्निकार्यम् औपासनम् अग्निहोत्रं न भवति तावत् पर्यन्तं रात्रिभोजनं न कर्तव्यम्। एतत् सर्वं समाप्य एव रात्रिभोजनं कर्तव्यम्। एतावता सायं सन्ध्यासमये सन्ध्यावन्दनादिविधीनां विषये ततश्च तत्पूर्वं सत्सङ्गविषये किञ्चित् चिन्तनं कृत्वा अद्यतन सदाचारस्वरूपे यच्चिन्तनं तस्य समापनं कुर्मः। सूर्यास्तानन्तरं दीपाराधनादिकं गृहकार्याणि कथं भवेयुः देवतापूजनादिकं कथं कुर्यात् कर्तव्यं रात्रिभोजनस्य विशेषः कियः एवं ये अनन्तरकाले कर्तव्याः धर्माः तेषां विषये चिन्तनं वयम् आगामिनि भानुवासरे कुर्मः। एतावता अद्यतनं चिन्तनं समापयामः। सर्वेभ्यः धन्यवादाः प्रणामाः। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ओम तत्सत्। जयतु भारतं जयतु संस्कृतम्। अवश्यं सर्वे संस्कृतं पठन्तु अवश्यं सर्वे संस्कृतं वदन्तु
अवश्यं सर्वे संस्कृतं शृण्वन्तु। संस्कृतं सुलभं, संस्कृतं सरलं, संस्कृतं मधुरं, संस्कृतं मम, संस्कृतं सर्वेषां, संस्कृतं सर्वत्र इति संकल्पेन वयम् अग्रे चलामः। वेदसंस्कृतिसमितेः अध्यक्षाः अस्मिन् विषये अग्रे संस्कृताभ्यासं कारयन्ति। अवश्यं सर्वे संस्कृताभ्यासं कुर्वन्तु। अन्याः अपि काचन सूचनाः सन्ति, काश्चन सूचनाः, ताः सर्वाः सूचनाः ज्ञात्वा श्रुत्वा विचार्य अद्यतन अ, इदं सत्रं वयं समापयामः। इदानीं तिष्ठामि। धन्यवादाः। धन्यवादः महोदय, प्रणमामि। अस्तु, अनन्तरं किञ्चित् समयपर्यन्तम् अत्र कोऽपि वक्तुमिच्छन्ति वा, कोऽपि स्व अभिप्राय नमस्कार, हरि ओम। वक्तुमिच्छन्ति वा? जया गंगाधर महोदय, कृपया आगच्छन्तु। నేను ఇప్పుడే సంస్కృతం నేర్చుకోవటం మొదలు పెట్టానండి. సో నేను సంస్కృతంలో మాట్లాడలేను, కొన్ని రోజులు అయింది. न्यूनातिन्यूनं मम नाम, मम ग्रामम् इत्यादि అంటే నా అంటే न्यूनातिन्यूनं। నాకు గురువు గారు చెప్పిన ప్రసంగంలో నాకు కొన్ని డౌట్స్ ఉన్నాయి, దాని గురించి అడగాలనుకున్నాను. ఇవాళ కుదరదని చెప్పారా, నాకు కొంచెం అర్థం కాల. అంటే ఇప్పుడు వారు చెప్పేది అయిపోయిందన్న ఈ సెషన్లో. అవునండి, చెప్పడం పూర్తయింది. ఆ, మీకు ఏదైనా సంశయం ఉంటే అడగండి, తప్పకుండా అడగొచ్చును. మీకు అర్థమైందా సంస్కృతం మరి? అర్థమైనంత వరకు చేసుకోగలిగాను. అందుకని కొన్ని చోట్ల డౌట్ ఉన్నది రాసుకున్నా నేను. కొన్ని చోట్ల ఇది చెప్పండి, చెప్పండి. ఎస్పెషల్లీ ఉపనయ సారీ సంధ్యావందనం గురించి నాకు కొన్ని ప్రశ్నలు ఉన్నాయండి. అడగండి. సంధ్యావందనం అగ్నికార్యం. ఇప్పుడు బ్రహ్మచారికి అగ్ని కార్యము ఉదయం సాయంత్రం ఆ, తప్పనిసరిగా చేయాలనే శాస్త్రమా, లేకపోతే యథాశక్తి ఏదో ఒక పూట చేయాలన్నా ఏంటి దాని గురించి? ఆ తర్వాత త్రికాల సంధ్యావందనంలో మధ్యాహ్న సంధ్యావందనం, అది కూడా మనకి శాస్త్రం తప్పనిసరిగా చేయాలని ఉంటుందా? అది శక్తి అనుసారమా? అంటే స్కూల్కి అది వెళ్తారు పిల్లలు కాబట్టి. ఆ తర్వాత సంధ్యావందనం కాల నిర్ణయం గురించి చెప్పారు ఆ గురువు గారు, నాకు కొంచెం అది అర్థం కాలేదు. ఆ తర్వాత గాయత్రి జపం గురించి కూడా చెప్పారు, ప్రస్తావించారు. అది ఎన్ని సంఖ్య చేయాలి ఏదో చెప్పారు, అది నాకు అర్థం కాలేదు. తర్వాత ఇప్పుడు ప్రయాణం అది చేస్తాం అంటే మేము ఆస్ట్రేలియాలో ఉంటాము. ఇండియా వచ్చినప్పుడు అట్లా ఒక నెల 2 నెలలు అట్లా తీర్థయాత్ర కానీ బంధువుల ఇంటికి కానీ అట్లా వెళ్తూ ఉంటాం. అప్పుడు అగ్ని కార్యం సంధ్యావందనం కుదురుతుంది, అగ్ని కార్యం కొంచెం ఇబ్బంది అవుతుంది. అప్పుడు దానికి ఎట్లా అట్లా చేయలేని పరిస్థితిలో ప్రాయశ్చిత్తం ఉంటుంది, అది ఎలా, దానికి ఏమంటారు శాస్త్రంలో? ఇవి గురువుగారు చెప్పిన విషయంలో. ఇంకోటి నాకు ఉపాకర్మ గురించి, ఉపాకర్మ తర్వాత రోజు గాయత్రి హోమం చేస్తారు. అంటే వేద పాఠశాలలో చేశారు మొన్న పోయినసారి, మా అబ్బాయి అక్కడ చేసుకున్నాడు మొదటి ఉపాకర్మ. సో దాని గురించి తెలుసుకోవాలి అని అనుకుంటున్నాను. अस्तु, अस्तु महोदय, धन्यवादः। महोदय, काप्रे महोदय, हरि ओम्। श्रुतवान् वा महोदय? सर्वं श्रुतवान्। जया गंगाधर। आम् महोदय। గురువు గారి పాదాలకు నమస్కారం అండి. నమస్కారం జయ గారు, మీ మాటలు విన్నాను. మీ ప్రశ్నలు చాలా బాగున్నాయి, సమంజసమే. అన్నిటికీ సమాధానం ఆ, ఇప్పుడు ఆ, చెప్పడం ఆ, కుదరకపోవచ్చు. మీరు నా నంబర్ తీసుకోండి, సావకాశంగా మనము మాట్లాడితే, ఎందుకంటే చాలా ప్రశ్నలు ఉన్నాయి, టైం పడుతుంది అన్నిటికీ సమాధానం చెప్పాలి అంటే, మీరు తెలుసుకోవాలి అంటే. నా నంబర్ మీరు నోట్ చేస్తారు అంటే చెప్తాను. చెప్పండి. 9490 9490 6846 6846 75. 75. ధన్యవాదం. నమస్కారం. సరే. చాలా సంతోషం. అయితే దాదాపు మీరు అడిగిన అనేక ప్రశ్నానికి సమాధానం ఈ క్రమంలోనే ఇంతకు పూర్వం అయింది. ఆ, అంటే ఇది కొత్త విషయం కాదు.
కానీ మీరు కొత్తగా జాయిన్ అయ్యారు. అవునండి. తర్వాత మీతో ప్రత్యేకంగా తెలుగులో మాట్లాడాలి. సో మనము తర్వాత మాట్లాడాలి. ఇది సంస్కృత సెషన్. సరే. అస్తు అస్తు. నమస్కారం. ఇప్పుడు సంస్కృతంలో ఏమైనా వాక్యాలు చెప్పాలంటే ఇది నాకు ఫస్ట్ సెషన్, ఇది ఎలా నడుస్తుందో కూడా తెలియదు నాకు. అదే అదే ఆనంద్ గారి అభిప్రాయం, తర్వాత మా ప్రభాకర్ శర్మ గారి అభిప్రాయం అంటే కనీసం ఒక వాక్యమైనా మీ నోటి నుంచి సంస్కృతం రావాలి. మమ చెప్తాను. నామ జయ, అహం చెప్తాను. ఆస్ట్రేలియా దేశే వసామి, ఏతావద్వా భవత్యాః ముఖాత్ వయం శ్రోతుమిచ్చామः. ఆమాచార్య. అస్తు అస్తు. మమ నామ జయ, గంగాధర్ జయ. अहम् आस्ट्रेलियादेशे पर्त् नगरे वसामि. उत्तम उत्तम. तर्हि भवती संस्कृतं जानाति. अस्तु अस्तु. इदानीम् अन्येषाम्. आनंद महोदय अग्रे. अस्तु. भवती किं करोति महोदय? अहं इदानीं और् नौ गृहिणी अस्ति. पूर्वेण अहं चार्टर्ड् अकौण्ट् फैनान्स् मैनेजर् वृत्ति. अस्तु अस्तु. तत्र आस्ट्रेलिया देशे अपि संस्कृतभारती अस्ति, जानाति वा? आम् आचार्य, अहं पठामि संस्कृतं. प्रवेश अहं पठामि, अहं जायिन् कुर्वः, तेलुगु मध्ये जायिन् कुर्वः. प्रवेश तेलुगु मध्ये ఐ కెనాట్ రీకాల్ ద వర్డ్స్, బట్ నేర్చుకుంటున్నాను. 2 చోట్ల నేర్చుకున్నాను. పరీక్ష అంటే ప్రవేశ కట్టాను. అత్యుత్తమం. అస్తు మహోదయ, ధన్యవాదः. అనంతరం సీతారామమూర్తి మహోదయ, किमपि वक्तुम् इच्छन्ति वा? प्रश्नः अस्ति वा? हरि ओम्. బై మిస్టేక్ టచ్ అయిందని నేనేం చెప్పాను. अस्तु अस्तु, चिन्ता नास्ति. अस्तु, अन्य कोऽपि कृपया वक्तुम् इच्छन्ति चेत् आगच्छन्तु. कर्नल् हरिप्रसाद् महोदय वा? संस्कृतेन नागेन्द्रबाबु, ललिता कुमारी, तिरुमलय्य महोदय. नमस्कारः महोदय. तिरुमलय्य. भवान् तु वक्तुं शक्नोति. मम नाम तिरुमलय्य. उत्तमम्. अहं भाग्यनगरे अहं भाग्यनगरे कोत्तपेट् प्रान्ते वसामि. उत्तमम्. किम् उद्योगं करोति? अहं विश्रान्तः तन्त्रज्ञः. अस्तु. महोदय, भवतः संस्कृतव्यवसायं स्थगितं वा? स्थगितं महोदय, स्थगितम्. अरे कृपया परीक्षां लिखन्तु. अहं कोविदः उत्तीर्णवान्. उत्तीर्णः वा? अस्तु. इदानीं किं करोति? कोविद इन् कोविड्. अस्तु. अनन्तरं तु किञ्चित् ज्ञानदानं करोतु. अहं प्रयत्नं करोमि महोदय. अस्तु अस्तु महोदय, धन्यवादः. धन्यवादः. किमपि सर्वेभ्यो किमपि अभिप्रायं वा, किमपि सन्देहं वा, अनुमानं वा वक्तुम् इच्छन्ति चेत् वक्तुं शक्नोति महोदय. तिरुमलय्य महोदय, कृपया वदन्तु. अस्तु. अपि अन्यद् अस्तु, अन्यजनाः वदन्ति. शृण्वतु. अस्तु. VS लक्ष्मी महोदय, वक्तुम् इच्छन्ति वा? आं महोदय, नमो नमः सर्वेभ्यः.
मम वदन्तु। नाम लक्ष्मी, अहं पुणे नगरे वसामि। हम्म, अहं अहं वक्तुम् इच्छामि। प्रत्येकसत्रं अस्माकं समृद्ध प्राचीन सांस्कृतिक आध्यात्मिक मूल्यानां च विषये अतीव शिक्षा प्रद प्रदः अस्ति। अतः मह्यं प्रत्येकसत्रं रोचते। उत्तमम्। अपि तु सर्व शब्दानाम् अहं न अंडरस्टैंड जानामि। अंडरस्टैंड इज डिफरेंट। जानामि इज नो। अवगन्तुं अवगन्तुं न शक्नोमि। जानामि अपि उपयोगं कर्तुं शक्नुमः। धन्यवादः। संस्कृतमाध्यमे जानामि इत्युक्ते ज्ञानं नास्ति इति। अत्र हिंदी माध्यमे जानामि इति गच्छति इति अर्थम् आगच्छति। संस्कृतमाध्यमे जानामि इत्युक्ते ज्ञानं नास्ति। जानामि न जानामि ज्ञानं नास्ति इति। कॉम्प्रिहेंड वक्तुम् इच्छामि। कॉम्प्रिहेंड अस्तु, अवगमनम्। धन्यवादः। अस्तु, धन्यवादः। अनन्तरम् अन्य कोऽपि अस्ति चेत् कृपया वदन्तु। सुरेश बाबू, सूरत्, ललिता कुमारी, दुर्गा महोदय, दुर्गा नोरी। अस्तु अस्तु। अत्र अस्माकं आकेళ్ళ प्रभाकर राव महोदय किञ्चित् आरोग्यविषये नास्ति, किञ्चित् वैद्य। आम्, ललिता कुमारी महोदय। नमस्कारं महोदय। मम नाम ललिता कुमारी। अहं भाग्यनगरे आल्वाल् प्रान्ते वसामि। अहं संस्कृतं स्वल्पं जानामि। उत्तमम्। संस्कृतेन सम्भाषणं कर्तुम् इच्छा ఉంది అనడానికి ఏమనాలో అస్తి నేర్చుకుంటాను। न महोदय, इदानीं तु भवती सम्भाषणं करोति एव। भवती यत् वदति मम अवगमनम् अभवत्। अर्थात् भवती सम्भाषणं करोति एव। सम्यक्, उत्तमरीत्या भवती सम्भाषणं करोतु। एवमेव। मम भर्ता रिटैर्ड DGM BSNL। मम पुत्रिका माइक्रो इन्श्योर कंपनीयाम् उद्योगं करोति। कार्यालये उद्योगं करोति। मम पुत्रः MCA చేస్తున్నాడు, చదువుతూ పఠతి। అహం కోవిడ్ పరీక్షార్థం శిక్షణం తీసుకుంటున్నాను। అహం స్వీకరోమి। महोदय, अत्र कारणं किं? पुनः पुनः वदामः चेत्, पुनः पुनः सम्भाषणं चेत् अत्र अधिकानि पदानि ज्ञातुं शक्नुमः। अभ्यासं न कुर्मः चेत् न भवति। अत्र अस्माकं गीतमस्ति खलु, ध्यायामि संस्कृतं सम्यक्। अर्थं किम्? अत्र वयं चिन्तयामः तेलुगु माध्यमे। स्नानं करोमि, पचनं करोमि, दन्तधावनं करोमि इति तेलुगु माध्यमे वयं चिन्तयामः, ध्यानं कुर्मः।
संस्कृतमाध्यमे कुर्वन्ति। ఆ, हा? ఆ, आम्, अन्नं ఆ, ददामि, धनं ఉమ్, स्वीकरोमि, ఉమ్, बहिः गच्छामि, आपणं गच्छामि, हा? शाकान् क्रीणामि इत्यादि मनसि संस्कृतेन ध्यायतु। ध्यायामि संस्कृतं सम्यक्। సమ్యక్ ఆం ఆం మహోదయ लघु लघु वाक्यानि, ఉమ్, बृहत् वाक्यानि न आवश्यकम्। ఆ, आपणं गच्छामि, जलं पिबामि, काफीपेयं पिबामि, चायं पिबामि, पचनं ఆ, करोमि, एवं प्रयाणं करोमि, ఉమ్, आह्वानं करोमि, ध्यानं करोमि, पूजां ధ్యానం करोमि ఆ, इत्यादि सुलभ पदानि खलु। ఉమ్, अत्र पुनः पुनः तदनन्तरम् अत्र बहवः वस्तूनि सन्ति गृहे, ఆ, तत्र स्थापयन्तु। शीतलयन्त्रमस्ति, व्यजनं, वस्तुधानि, आसन्दः इत्यादि अपि तत्र स्थापयन्तु। ఉమ్, स्थापयति वा? न లే. स्थापयति। स्थापयति चेत् किं भवति? भवतः पतिदेवः अपि पश्यन्ति, दृष्ट्वा ఆ, पठन्ति। अन्य अतिथिजनाः आगच्छन्ति गृहे, ఉమ్, ते अपि पश्यन्ति, ते अपि जानन्ति। ఆ, एकवारं पठन्ति, द्विवारं पठन्ति, त्रिवारं पठन्ति, वारं वारं पठित्वा किं भवति? ते अपि जानन्ति। ఆం एवमपि कुर्वन्तु महोदय। अत्र संस्कृतप्रचारं भवति एवं करोति चेत्। ఆ, भवती एव नास्ति, सर्वेषां प्रति ఆం मम ఆం प्रार्थना ఆం तु మహోదయ एवमेव। मम ఆ, प्रार्थना तु एवमेव। अत्र स्टिक्कर् आगच्छति खलु, स्टिक्कर् स्थापयतु। ఓ द्वारम् अत्र स्थापयतु, ఉమ్, वातायनं स्थापयतु, ఆ, दीपः, दण्डदीपः, ఆం व्यजनम् इत्यादि, आसन्दः, బోర్డులో రాసి పెట్టుకుంటాను ఆం ఆం మహోదయ आसन्दः। కృష్ణ పలకే न లే- न कृष्णफलकं नास्ति महोदय। अत्र ఆ, स्टिक्कर् ఆహా आपणे प्राप्तुं शक्नुवन्ति खलु। ఆ, स्टिक्कर् स्वीकृत्य लिखित्वा ఆహా, तत्र स्थापयन्तु। ఆ, ఓకే ఆం మహోదయ अस्तु। గుడ్ हम्म। నమస్తే अस्तु, नमस्कारः, धन्यवादः। जया गंगाधर महोदय। इति सूचनायां बहु उत्तमानि स्टिक्कर् स्थापयन्ति। आम् इदुना पोस्टर् आम् पोस्टर् मध्ये स्टिक्कर् स्थापयन्ति, बहु उत्तमम्। आम्, उत्तमं भवति आ, महोदय। अत्र अस्माकं प्रति एव नास्ति, अतिथयः आगच्छन्ति, बालकाः आगच्छन्ति, क्रीडन्ति, तस्मिन् समये अपि पश्यन्ति, आम्, दृष्ट्वा पृच्छन्ति, अरे आहा, इति तस्मिन् समये वयं वक्तुं शक्नुमः। संस्कृतमाध्यमे आसन्दः, संस्कृतमाध्यमे वातायनं, संस्कृतमाध्यमे द्वारं, वस्तुधानि इत्यादि। अनन्तरं किं भवति? ते अपि स्वगृहे स्थापयन्ति। इदु सेशन् सेण्टेन्स् वचनं कृत्वा अदु स्पाण्टेनियस् प्रिपेर् ऐ केन् प्रिपेर् अण्ड् कम्। आगामि रविवासरे आगच्छन्तु। तस्मिन् समये किञ्चित् विना दोषसहितमपि चिन्ता नास्ति, दोषसहितं वदति चेदपि दोष परिष्कारं कर्तुं शक्नुमः, चिन्ता नास्ति। उत्तम आलोचना अस्ति। आगामि रविवासरे लिखित्वा आगच्छन्तु, लिखित्वा आगत्य पठन्तु, चिन्ता नास्ति। किमपि कथा पठन्तु, रामायणतः वाक्यानि पठन्तु। रामायणकथा अस्ति खलु, रामायण इतिहासे लघु लघु कथाः सन्ति। पुस्तकं लघु लघु कथा पुस्तकं नास्ति महोदय। अदु संस्कृतभारती बहूनि पुस्तकानि अहं पर्चेस् सन्ति। क्रीतवती तेलुगु माध्यमे
क्रयणं विक्रयणम् अस्ति खलु संस्कृतमाध्यमेपि एवमेव क्रयणं करोमि प्रयाणं करोमि ओके धन्यवादः आम् अस्तु धन्यवादः अस्तु अनन्तरं आ, 20 निमेषपर्यन्तम् इदानीं तु 5:30 अभवत् 20 वा 25 निमेषपर्यन्तं वयं संस्कृतमाध्यमे सुलभतया कथं वक्तुं सम्भाषणं कर्तुं शक्नुमः सम्भाषणमेव लेखनं पठनम् अन्यत् विषयमस्ति प्रप्रथमं तु सम्भाषणं कथं कर्तुं शक्नुमः इत्येव वयं प्रयत्नं कुर्मः अस्तु अहं दर्शयामि पवर् पायिण्ट् प्रेजेण्टेशन् अस्ति अहं विस्मृतवान् अस्माकं आकेल्ल प्रभाकर राव् महोदयः किञ्चित् दन्तबाधा अस्ति अतः सः न आगतवान् अतः एव अहम् एवं स्वीकृतवान् किञ्चित् वदामि इति किञ्चित् पाठयामि इत्युक्ते किञ्चित् अहं जानामि एतत्तु वक्तुम् इच्छामि अस्तु अस्तु अत्र पवर् पायिण्ट् प्रेजेण्टेशन् अस्ति अत्र दर्शयामि दर्शयित्वा कथं सुलभतया तेलुगुजनाः संस्कृतमाध्यमे वक्तुं शक्नुमः इति वयं पश्यामः पश्यन्तु बहु सुलभं भवति अस्तु वयं तु जानीमः अहं मम इत्यादि पदानि अहम् इत्युक्ते नेनु अहम् इत्युक्ते नेनु मम इत्युक्ते नादि इति अत्र मम नाम आनन्दकुमारः इति अहं संस्कृतभारत्याः कार्यकर्ता इति मम अहम् अस्तु अत्र पश्यन्तु करोति करोति इति पदमस्ति अत्र तेलुगुमाध्यमे अस्ति करोति तेलुगुभाषायाम् एकं पदमस्ति चेशानु इति एतत् पदम् उपयोगं कृत्वा तेलुगुमाध्यमे वयं बहूनि वाक्यानि वक्तुं शक्नुमः कथं पश्यन्तु स्नानं చేస్తాను దంతధావనం చేస్తాను అల్పాహారం చేస్తాను పఠనం చేస్తాను ప్రయాణం చేస్తాను ధ్యానం చేస్తాను వ్యాయామం చేస్తాను సంధ్యావందనం చేస్తాను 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 తెలుగు మాధ్యమే अस्ति ఏకం పదమేవ క్రియాపదం చేస్తాను इति अत्र किं पदस्य उपयोगं कुर्मः स्नानं दन्तधावनं अल्पाहारं प्रयाणं आह्वानं ध्यानं व्यायामं संध्यावन्दनं एतानि सर्वाणि पदानि संस्कृतपदानि अतः किं कर्तुं शक्नुमः చేస్తాను इति पदं निष्कास्य करोमि इति पदस्य उपयोगं करोतु करोमि इत्युक्ते करोमि చేస్తాను अत्र दन्तधावनं करोमि स्नानं करोमि ध्यानं करोमि व्यायामं करोमि प्रयाणं करोमि आह्वानं करोमि शयनं करोमि दर्शनं करोमि विक्रयणं करोमि क्रयणं करोमि इत्यादि उपयोगं कर्तुं शक्नुमः अत्र करोमि इत्युक्ते अहं करोमि अहं
स्नानं करोमि। अहं कर्पूरनीराजनं ददामि। स्मरति वा? प्रातःकाले पूजासमये अहं कर्पूरनीराजनं ददामि। अहं नैवेद्यं निवेदयामि। अहं दीपं दर्शयामि इत्यादि पदानि अपि अस्ति। एवमेव करोमि इति पदस्य उपयोगं कृत्वा सर्वम् अहं श्रीवेङ्कटेश्वर दर्शनं करोमि इति। अनन्तरं करोति करोति इत्युक्ते చేస్తాడు చేస్తాడు। रामः स्नानं करोति। रामः प्रयाणं करोति। रामः शयनं करोति। रामः व्यायामं करोति। रामः ध्यानं करोति। रामः संध्यावन्दनं करोति। एवमेव सीता स्त्रीलिङ्गं। सीता पचनं करोति। पचनम् इत्युक्ते वंट। सीता पचनं करोति। सीता प्रक्षालनं करोति। प्रक्षालनं जानाति? तेलुगु माध्यमे अस्ति। सीता पात्र प्रक्षालनं करोति। सीता वस्त्र प्रक्षालनं करोति। संस्कृतवाक्यमेव। अत्र करोति उपयोगं करोतु। सीता वस्त्र प्रक्षालनं तेलुगु माध्यमे अस्ति। सीता वस्त्र प्रक्षालनं करोति। सीता अमेरिका प्रयाणं करोति। सीता बेंगलूरु प्रयाणं करोति। उत्तमं शुद्धवाक्यमस्ति। बालकः गणितपठनं करोति। शुद्धं। शिक्षकः गणितपाठनं करोति। पठनं पाठनं पठनम् इत्युक्ते अहं पठनं करोमि। शिक्षकः पाठनं करोति इति सुलभतया वक्तुं शक्नुमः। अस्तु, एतदस्ति वर्तमानकालः। वर्तमानकाले अद्य इति। अद्य अद्य रविवासरः इति वर्तमानकालम्। अद्य रविवासरः। अद्य मम पुत्रः गणितं पठति। अद्य अहं रामायणं पठामि। अद्य अहं प्रातःकाले संध्यावन्दनं करोमि। करोमि करोति एतानि सर्वाणि वर्तमानकाल एकवचनम्। अस्तु, अनन्तरं बहुवचनम्। अत्र बालकः पठनं करोति, किन्तु बालकाः सन्ति बहवः, एकं नास्ति। बालकः तु एकमेव, एकवचनं। बालकाः इति बहुवचनं। बालकाः पठनं कुर्वन्ति। बालकाः संध्यावन्दनं कुर्वन्ति। अत्र गुरुकुले बालकाः संध्यावन्दनं कुर्वन्ति। गुरुकुले शिक्षकाः वेदपाठनं कुर्वन्ति। गुरुकुले बालकाः वेदपठनं कुर्वन्ति इति। कुर्मः इति करोमि, अहं करोमि एकवचनमस्ति। बहवः कुर्वन्ति। तत्र वयं कुर्मः। वयं वेङ्कटेश्वर दर्शनं। वयम् इत्युक्ते मम कुटुम्बं, मम परिवारं। मम परिवारं वेङ्कटेश्वर दर्शनं कुर्मः इति। मम परिवारं वेङ्कटेश्वर दर्शनं कुर्मः, वयं कुर्मः इति। अस्तु, एतत् अस्ति वर्तमानकालः। अत्र पश्यन्तु, भविष्यत्कालः करिष्यति। अत्र उदाहरणवाक्यं। नरेन्द्र मोदी महोदयः अद्य प्रवचनं करोति। अद्य रविवासरः। नरेन्द्र मोदी महोदयः सोमवासरे बेंगलूरु नगरे प्रवचनं करिष्यति। सोमवासरम् इत्युक्ते श्वः
श्वः सोमवासरः भविष्यत्कालम् नरेन्द्रमोदी महोदयः अद्य हैदराबाद नगरे प्रवचनं करोति भाषणं करोति प्रवचनं नास्ति भाषणं करोति नरेन्द्रमोदी महोदयः नरेन्द्रमोदी महोदयः सोमवासरे बेंगलूरु नगरे भाषणं करिष्यति अस्तु करिष्यामि अहं करिष्यामि अहं सोमवासरे प्रातःकाले प्रयाणं करिष्यामि अहं सोमवासरे सायंकाले आह्वानं करिष्यामि अहं सोमवासरे प्रातःकाले मध्याह्नकाले सायंकाले संध्यावन्दनं करिष्यामि इति करिष्यति करिष्यामि सुलभतया संभाषणं कर्तुं शक्नुमः भविष्यत्काले बहुवचनं करिष्यन्ति करिष्यामः अत्र करोति कुर्वन्ति करिष्यति करिष्यन्ति करिष्यामि करिष्यामः अस्तु अनन्तरं भूतकालः भूतकालः इत्युक्ते अद्य रविवासरः शनिवासरः शनिवासरः इति भूतकालः शनिवासरः शुक्रवासरः गुरुवासरः भूतकालम् अस्तु शनिवासरे अहं रामायण पठनं कृतवान् अत्र कृतवान् इति आगच्छति अत्र कृतवान् भूतकालं श्रीरामचन्द्रः लङ्कानगरे संहारं कृतवान् कस्य संहारं कृतवान् रावणस्य संहारं कृतवान् अस्तु अत्र संहारं कृतवान् वानराः समुद्रे किं कृतवन्तः वारधि निर्माणं कृतवन्तः बहुवचनं वानराः निर्माणं कृतवन्तः इति अस्तु कृतवती इति स्त्रीलिङ्गं भवति सीता विवाहं कृतवती सीता लङ्कानगरे अशोकवृक्षस्य अधः ध्यानं कृतवती श्रीरामध्यानं कृतवती इति कृतवत्यः इति बहुवचनम् अस्तु एतावता 12 पदानि देयर आर 12 वर्ड्स 12 पदानि उपयोगं कृत्वा संस्कृतमाध्यमे वाक्यनिर्माणं सुलभतया कर्तुं शक्नुमः मुख्यतया तेलुगु जनाः हिंदी माध्यमे अपि अस्ति हिंदी माध्यमे करो इति करोति हिंदी माध्यमे अपि एवमेव पदानाम् उपयोगं कृत्वा सम्भाषणं कर्तुं सुलभतया सम्भाषणं कर्तुं शक्नुमः अस्तु इदानीं किञ्चित् अभ्यासं कुर्मः वा अभ्यासं कुर्मः इति वदति चेत् कृपया अनम्यूट करोतु अहम् आह्वयामि करोति करोमि पदानि उपयोगं कृत्वा वाक्यनिर्माणं करोतु वाक्यनिर्माणं कर्तुं प्रयत्नं कुर्वन्तु अस्तु आगच्छन्तु हरि ओम् कृपया आगच्छन्तु आम् उमा रामन् महोदय नमस्कारः महोदय नमस्कारः किमस्ति कथमस्ति अस्तु ఎలా ఉన్నారు सम्यक् सम्यक् महोदय सम्यक् अस्ति भवती अत्र अस्ति वा अस्तु भवत्याः कोविदा अभवत् वा अभवत् कोविदा लिखितवती वा आम्
उत्तमं वदन्तु महोदय प्रोत्साहनार्थं करोति करोमि उपयोगं कृत्वा वदन्तु अहं अच्छा करोति आं करोति करोमि आ, नो चेत् भविष्यत्कालमपि भूतकालमपि अहं भोजनं करोमि उत्तमम् मम पुत्रः भोजनं करोति आम् अहं चलवाणी माध्यमे जूम मीटिंग पश्यामि सम्भाषणं करोमि संभाषणं करोमि भाषणं करोमि संभाषणं करोमि आम् मम भ्राता निद्रा करोति आम् उत्तमं निद्रां करोति इति निद्राम् अच्छा निद्राम् निद्रां करोति इति वक्तव्यम् ओके अहं सन्ध्यासमये विष्णुसहस्रं शृणोमि उत्तमं शृणोमि मम पुत्रः सन्ध्यासमये कंप्यूटर् पश्यति उत्तमम् उत्तमं कंप्यूटर् सङ्गणकं सङ्गणकयन्त्रं सङ्गणकयन्त्रं सङ्गणकयन्त्रम् अस्तु अस्तु भवती सोमवासरे भोजनं करिष्यति वा आम् सोमवासरे अहं भोजनं करिष्यामि अस्तु सोमवासरे उपवासं न करिष्यति वा अद्य एकादशी अस्ति आम् अद्य अहम् उपवासं करोमि श्वः सोमवासरे उपवासं न करिष्यति न करिष्यामि शनिवासरे करिष्यति वा कृतवती वा न अस्तु शनिवासरे न कृतवती न कृतवती ధన్యవాదాలు ఆగచ్చంతు అన్య జనాः अपि అంటే మిగతా వాళ్ళు కూడా భయపడవద్దు ఒక్కసారి నోరు తెరిస్తే గనక సంస్కృతంలో తర్వాత అంతా సులభం అయిపోతుంది తప్పు చెప్తానేమో అని భయపడి చెప్పడం మానేస్తే అసలు చెప్పడమే అవ్వదు అలా కాకుండా తప్పు చెప్పేలా ఉంటే గనక తప్పు సరి చేసుకుని ప్రయాణం ముందుకెళ్తుంది ఇప్పుడు జూమ్ లో మీరు మాట్లాడితే ఇతరులు మాట్లాడేటప్పుడు ఇవి చెప్పగలం అనిపిస్తుంది కానీ తన దాకా వస్తే తగ్గు తెలియదు అన్నట్టుగా మీరు డైరెక్ట్ గా చెప్పండి అనేసరికి అంతా బ్లాక్ అయిపోతుంది ఏ వర్డ్ ఎప్పుడు తీయాలి అది బయటకు రావడానికి బ్లాక్ అయిపోతుంది మాట్లాడొచ్చండి సోనియా మహోదయ వక్తుమిచ్చతి వా आम् आम् वक्तुमिच्छामि वदन्तु अहं संस्कृतभाषां एकं वर्ष I started 1 year ago. एकवर्षपूर्वं अवदत् मेरे हिंदी ना तेलुगु ना हिंदी हिंदी में क्या बोलते हैं स्टार्ट शुरू किया another word आरंभं कृतवती yes अहं अमेरिके देशे वसामि अहम् अमेरिका देशे वसामि अहं तेलुगु भाषा न वदामि अहं कोंकणी भाषां वदामि अहं संस्कृतभाषा लिखित्वा वर्गे गच्छामि शुद्धं वाक्यं गच्छामि
जून् मासे मम एग्जाम् परीक्षा परीक्षा अस्ति। महोदय अत्र किं कर्तव्यं हिंदी भाषायां वा तेलुगु भाषायां वा आङ्ग्लपदान् विना प्रयत्नं करोतु। हिंदी भाषायामपि आङ्ग्लपदप्रयोगं मास्तु, तेलुगु भाषायामपि आङ्ग्लपदप्रयोगं मास्तु। प्रयत्नं कुर्वन्तु, संस्कृतं झटिति आगच्छति। अत्र प्रारम्भम् इति अस्माकं मनसि नास्ति, स्टार्ट् करोमि इति एव। भवान् सत्यं वदति। अस्तु, धन्यवादः। धन्यवादः। भवती किं करोति महोदय? उद्योगं करोति वा? अहं कार्यालयं गच्छति सोमवासरे शुक्रवासरे पर्यन्तं एनालिस्ट् अस्मि। उत्तमं। भवती परीक्षाः लिखति वा? संस्कृतभारत्याः परीक्षाः लिखति वा न वा? आम्, अहं प्रथमं वर्गे परीक्षा। प्रथमवर्गम् इत्युक्ते किमस्ति? नाम किं? वर्गस्य नाम किम्? It was this one, अभ्यासपुस्तकम्। अभ्यासपुस्तकम्, अस्तु। तत्र वा अमेरिकादेशे? अमेरिकादेशे। उत्तममार्गे भवती अस्ति, अग्रे गच्छन्तु। शुभं भूयात्। धन्यवादः। मैं पहली बार आई इस क्लास में, इस सेशन में। प्रथमवारं? मम प्रथमवारं अहं प्रथमवारं प्रवेशं करोमि। प्रवेशं करोमि। हिंदी पदं खलु? प्रवेश, हिंदी पदं प्रवेशं करोमि। तेलुगु माध्यमे अपि अस्ति प्रवेशं। सामान्यतया सर्वान् संस्कृतपदान् हिंदी माध्यमे तेलुगु माध्यमे अपि द्रष्टुं शक्नुमः। पदानि सन्ति एव। अस्तु। जया गंगाधर महोदय। आम् आचार्य, अहं संस्कृतपाठं पठामि। अहं परश्वः संस्कृतवाक्यं लिखिष्यामि। लेखिष्यामि। मम पुत्रः सायं सन्ध्या कृतवान्। सायं सन्ध्यावन्दनं कृतवान्। अद्य सायं सन्ध्या कृतवान्। अद्य कृतवान् नास्ति, कृतवान् भूतकालम्। राइट, फिनिश्ड, या राइट। मम ज्येष्ठपुत्रः मित्राणि जन्मदिन उत्सवः करिष्यामः। करिष्यामः सोमवासरे, मंगलवासरे, श्वः परश्वः करिष्यामः। उत्तमम्। अस्तु अस्तु, उत्तमं। प्रयत्नं करोतु महोदय, कष्टं नास्ति, बहु सरलतया आगच्छति, चिन्ता नास्ति। अस्तु, धन्यवादः। अनन्तरं कोऽपि अस्ति वा? कृपया आगच्छन्तु। హరి ఓం. ఎవరైనా ఒక్కరు ఇంతసేపు విన్న తర్వాత ఒక్కరు ధైర్యంగా ముందుకు రండి, భయపడద్దు. తప్పులు చెప్పినా పర్వాలేదు, తప్పులు చెప్పాలి. నిజానికి తప్పులు చెప్పినప్పుడే వాటి పరిష్కారం జరుగుతుంది. పరిష్కారం జరిగినప్పుడే తప్పులు లేకుండా మాట్లాడగలుగుతాం. అసలు మాట్లాడకుండా ఉండిపోతే అలాగే ఉంటాం మనం.
మాట్లాడకుండానే ఉంటాం ఇంకా. అందుకని దయించి రండి. ఆంజనేయులు మహోదయ, కృష్ణకుమార్ మహోదయ, భాస్కర ప్రశాంత్, ఎస్ విజయ, సురేష్ బాబు మహోదయ అస్తు. కోపీ न आगच्छति चेत् समापनं कुर्मः. आकेళ్ళ बाबू महोदय, भवान् किमपि वक्तुम् इच्छन्ति चेत् वदन्तु, नो चेत् समापनं कुर्मः. स्वस्ति. स्वस्ति श्लोकान् अहं पठामि. अस्तु अस्तु, धन्यवादः. ॐ स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यं, लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः, पृथिवी सस्यशालिनी, देशोऽयं क्षोभरहितः, ब्राह्मणाः सन्तु निर्भयाः। अपुत्राः पुत्रिणः सन्तु, पुत्रिणः सन्तु पौत्रिणः, अधनाः सधनाः सन्तु, जीवन्तु शरदां शतम्। सत्यं वद, धर्मं चर, स्वाध्यायान् मा प्रमदः। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते, पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। अस्तु, धन्यवादः। इदानीं वयं जनगणमन इति गीतम् अस्माकम् आकेళ్ళ डॉक्टर आकेళ్ళ बाबू महोदय गायन्ति। सर्वे कृपया उत्तिष्ठन्तु, वीडियो आन् कुर्वन्तु, अत्र किञ्चित् द्रष्टुमपि शक्नुमः। सर्वे कृपया। जनगणमन अधिनायक जय हे भारत भाग्य विधाता। कलवंगा विंध्य हिमाचल यमुना गंगा उच्छल जलधितरंगा। तव शुभ नामे जागे, तव शुभ आशीष मागे। गाहे तव जय गाथा, जनगण मंगलदायक जय हे भारत भाग्य विधाता। जय हे जय हे जय हे जय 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 हे। जय हिंद। जय हिंद। अस्तु, धन्यवादः। पुनः रविवासरे मिलामः। अस्तु, स्वस्ति। धन्यवादः।